श्रीरामचन्द्रस्तुति नमामि भक्तवत्सलं कृपालुशीलकोमलं भजामि ते पदाम्बुजं हयकामिनां स्वधामदं निकामस्यासुन्दरं बवाम्बुवादिमन्दरं प्रपुल्लकञ्चलोचनं मदादिजोषमोचनम् प्रलम्बबाहुविक्रमं बाहुविक्रमं प्रभो प्रमेय वैभवं निशङ्गचापचायकं धरं त्रिलोकनायकम् दिनेश वंशमण्डनं महेशचापकण्डनं मुनीन्द्रचित्ररञ्जनं सुरारिबृन्दभञ्जनम् मनोजवैरिवन्दितं ह्यजादिदेवसेवितं विशुद्धबोधविग्रहं समस्तदूषणापहं नमामि जानकीपतिं सुकाकरं सतां गतिं भजे स शक्ति सानुजं सशिपदि प्रयानुजम् द्वदङ्गरिसीमये पतन्ति नो सङ्कुले विविक्तवासिनः सदा भजन्ति मुक्तये मुदा निरस्य हीन्द्रियादिकं प्रयान्ति ते गतिं स्वकम् त्वमेकमद्भुदं प्रभुं निरीहमीश्वरं विभुं जगद्गुरुं स शाश्वतं तुरीयमेव केवलं भजामि भाववल्लभं सुयोगिनां सेव्यमन्वहम् ूपति न दोहमुर्विजापति प्रसीद मे मा ते पदाब भक्ति मे पटा ये स्तव दिव सदादे पदम व्रजंदी नात्र संशय द्विधीय भक्ति संयुता श्रीरामचंद्रस्तुति संपूर्ण